आप सबको जुड़ने के लिए दिल से धन्यवाद। और सबसे पहले हम गणेश जी का ध्यान करेंगे, उसके बाद विष्णु भगवान और लक्ष्मी जी का ध्यान करेंगे और उसके बाद पाठ को शुरू करेंगे। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। नारायण भगवान और लक्ष्मी जी का आवाहन करते हैं और पाठ शुरू करते हैं। शुक्लांबरधरं विष्णु शशिवर्धं चतुर्भुजं प्रसन्न वदनं ध्यायेत् सर्व विघ्नोपशान्तये। व्यासं वसिष्ठ नापातारं शक्ते पौत्रमकल्पसं पराशरात्मजं वन्दे सुक्तां तपोनिधं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्म विदये वसिष्ठाय नमो नमः। अभिकाराय शुद्धाय नित्याय परमात्मने सदेकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्त भूतानां भूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् पावनानि च सर्वश युधिष्ठिर शान्तनवं पुनरेभाषत। युधिष्ठिरुवाच किमेकं देवतं लोके किं वापेकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्वान् वा शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन् मुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नं सहस्रेण पुरुषः सतोथितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यानवस्तुवन्मस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्माणं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्वक्ता पुण्डरीकाक्षस्तवैर्चनरः सदा। परमं यो महातेज परमं यो महातप परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो व्यपिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुरषट्कारो भूतभव्य भवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागति। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वर। नारसिंह श्रीमान केशव पुरुषोत्तम सर्व सर्व शिव स्थानुर्भूतादिनिधिरव्ययः संभवो भवनो भर्ता प्रभव प्रभुरीश्वर। स्वयंभू शंभुरादित्य पुष्कराक्षो महाश्वन अनादिनिधनो धाता विधाता धातुरुत्तम अप्रमेयो ऋषिकेश पद्मनाभो मर प्रभु। विश्वकर्मा मनुस्त्वष्टा स्थविष्ट स्थविरो ध्रुव अग्रहाय शाश्वत कृष्णो लोहिताक्षः प्रतर्दन। प्रभुत स्निकुब्धामा पवित्रं मङ्गलं परं। ईशानः प्राणद प्राणो ज्येष्ठा श्रेष्ठा प्रजापति। हिरण्यगर्भो भूगर्भो माधवो मधुसूदन। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रम। अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान्। सुरेश शरणं शर्मा विश्वरेता प्रजाभव। अह संवत्सरो व्याला प्रयत्य सर्वदर्शन। अजः सर्वेश्वर सिद्ध सिद्धिद सर्वधिरच्युत। वृषा कपिर्मेयात्मा सर्वयोग विनिश्रित। वसुर्वसुमना सत्य समात्मा संमितः समा। अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृति। रुद्रो बहुशिरा भब्रु विश्वयोनि शुचिश्रुव। अमृत शाश्वत स्थानुर्बरारोहो महातप। सर्वग सर्वविद्वानुर्विश्वक्सेनो जनार्दनम। वेदो वेदविदं व्यङ्ग्यो वेदाङ्गो वेदवित् कवि। लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृत। चतुरात्मा चतुर्व्यूह चतुर्दुष्ट चतुर्भुज। वाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिज। अनघो विजयो नेता विश्वयोनि पुनर्वसु। उपेन्द्रो वामन प्रांशुर्मोघ शुचिरूर्जित। अतीन्द्रियः संग्रह संग्रो धृतात्मा नियमो यम। वेद वेद सदा योगी वीरः माधवो मधु। अतीन्द्रियो महामायो महोत्साहो महाबल। महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुति। अनिर्देवस्य श्रीमान् मेयात्मा महाधृधिक्। महेशवासो महीभर्ता श्रीनिवास सतां गति। अनिरुद्ध सुरानन्दो गोविन्दो गोविन्दां पति। मरीचिर्दमनो हंस सुपर्णो भुजगोत्तम। हिरण्यनाभ सुतपा पद्मनाभ प्रजापति। अमृतु सर्वदृक्सिंह सन्नधाता सन्धिमान् स्थिर। अजो दूर्मर्शन शास्ता विसुतात्मा सुरारिहा। गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रम। निमिषो निमिषसृग्वि वाचस्पतिरुधारधि। अग्रणी ग्रामणी श्रीमान् यायो नेता समीरन। सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दन। अह संवर्तको बहिर्नीलो धरणीधर। सुप्रसाद प्रसन्नात्मा विश्वदृग् विभु। सत्कर्ता सत्कृता साधुर्जह्वा नारायणो नर। असंख्ययो परमेयात्मा विशिष्ट शिष्ट कृच्छुचि। सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधन। वृषायी वृषभो विष्णुर्विष्पर्वा विशोधर। वर्धनो वर्धमानश्च विविक्त श्रुतिसागर। शुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु। नैकरूप बृहद्रूप शिपिविष्टा प्रकाशन। ओजस्तेजो धुतिधर प्रकाशात्मा प्रतापन। हृदय स्पष्टाक्षरो मंत्रश्चंद्रासुर्भास्कर धुति। अमृतांशुदवो भानु शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतु सत्य धर्म पराक्रम। भूत भव्य भवन्नाथ पवनः पवनो नलः। कामः कामकृतकान्तः कामः कामप्रदः प्रभु। युगादि कृदुगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित्। इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृष। क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधर। अच्युत प्रथितः प्राण प्राणदो वासवानुज। अपाम निधिरधिष्ठानं प्रमत प्रतिष्ठित। स्कंद स्कंधरो धुर्यो वरदो वायुवाहन। वासुदेवो बृहद्भानुरादिदेव पुरंदर। अशोकस्तारनस्तार शूर शौरिर्जनेश्वर। अनुकूल सदा सतावर्त पद्मी पद्म निवेक्षण। पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत्। महर्षिरिद्धो वृद्धात्मा महाक्षो गरुड़ध्वज। अतुलो सर्वो भीम समज्ञो हविर्हवि सर्वलक्षण लक्षणयो लक्ष्मीवान् समितिञ्जये विक्षरो रोहितो मार्गो हेतुर्दामोदर सह महीधरो महाभागो वेगवानमितासन उद्धवो शोभनो देव श्री गर्भ परमेश्वर करणम कारणम कर्ता विकर्ता गहनो गुहा व्यवसाय व्यवस्थान संस्थान स्थान दो ध्रुव परर्धि प्रमस्पस्तुष्ट पुष्ट सुवेक्षण रामो विरामो बीर्जो मार्गो नयो नयो नय वीर शक्तिमतां श्रेष्ठ धर्मो धर्म विदुत्तम वैकुंठ पुरुष प्राण प्राणद प्रणव पृथु हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्धोक्षज ऋतु सुदर्शन काल परमेष्टि परिग्रह उग्रह संवत्सरो दक्षो विश्रामो विश्वदक्षिण। विस्तार स्थावरस्थानु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधन अनिर्भिन्नस्थविष्टो भूर्धर्मयुपो महामख नक्षत्र नेमि नक्षत्री क्षम क्षाम समीहन यज्ञ युज्यो महजस्य क्रतुसत्रं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणं स्वप्न स्ववसो व्यापी नैकात्मा नैक कर्मकृत वत्सलो वत्सल वत्सरो वत्सलो वत्सी रत्न गर्भो धनेश्वर धर्म कुप धर्म के धर्मे सदसक्षरमक्षरम अभिज्ञाता सहस्रांशुर्विधाता कृत लक्षण अभिज्ञाता अभिज्ञाता सहस्रांशुर्विधाता कृत लक्षण गवस्तनेमि सत्वस्थ सिंहो भूत महेश्वरम आदिदेवो महादेवो देवेशो देव भृद्गुरु उत्तरो गोपितोर्गोप्ता ज्ञान गम्य पुरातन शरीरभूत भृद्भोक्ता कपीन्द्रो भूरि दक्षिण सोमपोमृतपः सोमः पुरु जित पुरुषोत्तम विनियोजय सत्संगो दासार्य सत्वतां पति जीवो विनीता साक्षी मुकुंदो मित विक्रम अम्भो निधिरनंतात्मा महोदधिशयोन्तक अजो महार्य स्वभाव्यो जित मित्र प्रमोदन आनंदो नंदो नंद सत्यधर्मा त्रिविक्रम कमहर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपद श्रीदशाध्यक्षो महाशृंगकृतान्तकृत महाबाराहो गोविंदो सुसेना कनकांगदी गुह्यो गंभीरो गहनो गुप्तश्चक्र गदाधर वेदा स्वांगोजित कृष्णो दीर्संघर्षनुच्युत वरुणो वारुणो वृक्ष पुष्कराक्षो महामन भगवान भगहानंदी बनमाली हलायुध आदित्य ज्योतिरादित्य सहिष्णुर्गति सत्तम सुधन्वाखन परशुर दारुणो द्रविण प्रद दिविस्पृग्व्यासो वाचस्पतिर्योनिज त्रिशाम सामग साम निर्वाणं भेज संभिषक् संन्यासकृच्छम शान्तो निष्ठा शान्तित परायणं शुभांग शान्तिद सन्नष्टा कुमुदः कुवलेशय गोहितो गोपितुर्गोप्ता वृषभाक्षो वृषप्रिया अनिवर्ती निवृत्तात्मा संक्षेप्त क्षेम कृच्छिव श्रीवत्सवक्ष श्रीवास श्रीपति श्रीमतांबर श्रीद श्रीश श्रीनिवास श्रीनिधि श्रीविभावन श्रीधर श्रीकर श्रेय श्रीमालोकत्राश्रय स्वच्छ स्वंग सतानंदो नंदिर्ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशय उत्तीर्ण सर्वतशूर्णीश शाश्वत स्थिर भूषयो भूषणो भूतिर्विशोक शोकनाशन अर्चिर्मानर्चिता कुंभो विशुद्धात्मा विशोधन अनिरुद्धो प्रतिरथ प्रमुद्धो वित्त विक्रम कालनेमि निहावीर सौरी शूर जनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरि कामदेव कामपाल कामी कांता कृतागम अनिर्देवस्य पूर्विष्णु वीरो नंतो धनंजय ब्राह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्मा ब्रह्म विवर्धन। ब्रह्मविद ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मण प्रिय महाक्रमो महाकर्मा महातेज महोरग महाक्रतुर्महायज्व महायज्ञो महाहवि। स्तभ्यस्तव प्रिय स्तोत्रम स्तुति सोत्तरन प्रिय पूर्णा पुरीता पुण्य पुण्य कीर्तिर्नामय मनोजवस्थीर्थ करो वसुरेता वसुप्रद वसुप्रदो वासुदेवो वसुर्वसुमना हवि। सद्गति सत्कृति सत्ता सद्विति सत्परायण सूरसेनो यदुश्रेष्ठ सन्निवास सुयामुना भूतवासो वासुदेव सर्वासुनिलयो नल दर्पहा दर्पदो दृप्तो दुर्धो था पराजित। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्त सतमूर्ति सतानन एकोनैकः सवः कं किं यतत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सल। सुवर्णवर्णो हेमाङ्गो वारङ्गश्चङ्गदागदि वीरहाभिसमशून्यो धृतशीलाचलश्चल अमानी मानदो मान्य लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सत्यमेधा धराधर तेजो वृषो धृतिधर सर्वशस्त्रभृताम्बर प्रगर्हो निग्रहो व्याघ्रो नैक शृङ्ग गदाग्रज। चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्बाहु चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रम दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह शुभांगलोक सारंग सुतंतुस्तु वर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागम। उद्धवो सुंदर सुंदो रत्ननाभ सुलोचन अर्को वाचसन श्रृंगी जयंत सर्वविजयी सुवर्ण बिंदुर्क्षोभ्य सर्ववागीश्वरेश्वर महाहर्तो महागर्तो महाभूतो महानिधि कुमुदा कुंदर कुंद प्रजन्य पावनो नील अमृतांशो मृतवपुः शिव सर्वज्ञ सर्वतोमुख सुलभ सुब्रत सुब्रत सिद्ध शत्रु जिच्छत्रुतापना न्याग्रो दोधुम्बरो शाश्वचारुरान्ध्रनिषूदन सहस्राचिः सप्तजिह्वा सप्तधा सप्तवाहन अमूर्ति नघो चिन्तयो भयकृत भयनाशन अनुर्बृहद कृश स्थूलो गुण भृन्नि गुणो महान् अधृत स्वधृत स्वास्थ्य प्रागवंशो वंशवर्धन भारभृत कथि योगी योगी स सर्वकामद आश्रम श्रम क्षाम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दंडो दमितादम अपराजित सर्वसहो नियंता नियमो यम सत्ववान सात्विक सत्य सत्य धर्म परायण अभिप्राय प्रियाहोर्य प्रिय कीर्ति कीर्ति वर्धन व्यायस गतिर्ज्योति सुरुचिर्हुत भूविभु रविर्विलोचन सूर्य सविता रविलोचन आनंदो भूत भोक्ता सुखदो नैकजोग्रज अनिर्भिन्न सदामर्षि लोकाधिष्ठानमद्भुत स्नात सनातन तमः कपिलः कपिरव्यः स्वस्तिद स्वस्तिकृत स्वस्ति स्वस्तिद भुक्त स्वस्ति दक्षिण आरद्रो कुंडली चक्री विक्रम ऊर्जित शासन शब्दातिग शब्दशः शिशिरः सर्वरीकर अक्रूरापेशलो दक्षो दक्षिणा शमिनाम्बर विद्वतमो वितभय पुण्य श्रवण कीर्तन उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशन वीरहा रक्षण संतो जीवन प्रियवस्थित अनंत रूप अनंत सृजित मन्युर्भयापह चतुरस्थो गंभीरा गंभीरात्मा विदिशो व्यादिशो दिशा अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगद जननो जन्मादि भीमो भीम पराक्रम आधार निलयो धाता पुष्पहास प्रजागर ऊर्ध्वग सत्पथाचार प्राणद प्रणवपन प्रमाणम प्राण निलय प्राणभृत प्राण जीवन तत्वं तत्त्वविदेकात्मं जन्म मृत्यु जरातिग भूर्भुवो स्वस्तरुस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यज्व यज्ञाङ्ग्यो यज्ञवाहन यज्ञभृग यज्ञकृत यज्ञ यज्ञ भुग यज्ञ साधन यज्ञांताकृत यज्ञ गुह्य मन्नमन। मन्नद एव च। आत्मयोनि स्वयं जातो वैखाना सामगायन देवकी नंदन सन्नष्ट क्षितिश पापनाशन शंखरंग शंख भृंगंदंगी चक्री सारंग धन्वा गदाधर रथांग पाणिर्क्षोभ्य सर्व प्राणिद ओम नम इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण परिकीर्तितं य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित्सो मुने च मानव वेदान्त वो ब्राह्मण स्याच्छत्रियो विजयी भवेत् वैश्यो धन समृद्ध स्याच्छूद्र सुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजात् भक्तिमान्य सदोस्थाय शुचिस्थगतमानस सहस्रं वासुदेवस्य नाम्नां मेत प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्रधानमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भवं क्वचिदाप्नोति वीर्यं तेजस्तविन्दति भवत्यरोगो धुतिमा बलरूपो गुणान्वित रोगार्तो मुच्यते रोगद्बन्धो मुच्यते बन्धनात् भवन भयान्मुच्यते भीतस्तु मुच्येतापन आपद दुर्गायति तरस्यासु पुरुषः पुरुषोत्तमं स्तुवन्नं सहस्रेणं नित्यं भक्तिसमन्वित वासुदेव श्रेयोमर्त्यो वासुदेव परायण सर्वपाप विशुद्धात्मं याति ब्रह्म सनातनं न वासुदेव भक्तानां न शुभं विदते क्वचित् जन्म मृत्यु जराव्याधि भयं नवोपजायते इमं स्तुवं धियान श्रद्धा भक्ति समन्वित युच्येतात्म सुख शांति श्री धृति स्मृति कीर्ति भी ना क्रोधो न मार्तस्य न लोभो न शुभामति भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे दोषचन्द्राक्नक्षत्राखं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मना ससुरासुर गन्धर्वो क्षयक्षोरगराक्षस जगद्वेषे वर्तते ते कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृति वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ च सर्वागमानचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युत ऋषया पितरो देवा महाभूतानि धावत जंगमा जंगमा चेदं जगन्नारायणोद्भवं योगो ज्ञान तथा सांख्यं विद्या शिल्पादिकर्म च वेदशस्त्राणि विज्ञामेत सर्वजनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतानेनेकस त्रिलोकाव्याप्तभूतात्मा भुक्ते विश्वभुग्व्य इयं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत इच्छेत पुरुषः श्रेयः प्राप्नु सुखानि च विश्वेश्वरमजं देवं जगतः प्रभववाप्यं भजन्ति ये पुष्कराक्षे न ते यान्ति पराभयं न ते यान्ति पराभवम्। ॐ नमः इति। श्री विष्णु सहस्रनाम संपन्न।